ओम मुनित्रयं नमस्कृत्य लुप्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु स्वार्थिकप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र पञ्चमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पञ्चमे पाठे वयं सर्वादौ तावत् तत्र पर्श्वादियौधेयादिभ्योऽणयम् इति सूत्रं पठितवन्तः। तत्र आयुधजीविसङ्घवाचिभ्यः एभ्यः क्रमात् अणयों स्तः स्वार्थे इति अर्थः दृष्टः। तत्र पार्शवः पार्शवौ पर्शवः यौधेयः यौधेयौ यौधेयाः इति इमानि उदाहरणानि दृष्टानि। ततः अभीजिद्विदवृच्छालावच्छिखावच्छमेवदूर्णावच्छ्रमदणोऽञै इति सूत्रं तत्र अस्माभिः पठितम्। अभिजिदादिभ्यः अण्णन्तेभ्यः स्वार्थे ञञ् स्यात्, ञञ् इति प्रत्ययः स्यात् इति तस्य अर्थः अस्माभिः दृष्टः। अभिजितः अपत्यम् आभिजित्यः वैदभृत्यः शालावत्यः शैखावत्यः शामीवत्यः और्णावत्यः शौमत्यः इत्यादीनि उदाहरणानि तत्र अस्माभिः दृष्टानि ज्ञेयन्तानि। तदनन्तरं ज्ञादयस्तद्राजाः इति सूत्रम् अस्माभिः पठितम्। तत्र उक्तं पूङाञ्ञः इत्यतः आरभ्य पूङाञ्ञौ ग्रामणी पूर्वात् इति सूत्रादारभ्य उक्ताः नाम ये प्रत्ययाः उक्ताः ते एतत् संज्ञाः स्युः नाम तेषां तद्राजसंज्ञा भवति इति अस्माभिः पठितं। ततः उक्तं तेन अस्त्रियां बहुषु लुक्, अस्त्रियां तत्र बहुषु लुक् भवति इति तत्र उक्तम्। अतः लोहितध्वजाः कपोतपाकाः कौञ्जायनाः बाध्नायनाः इत्यादीनि उदाहरणानि अस्माभिः तत्र साधितानि। ततः पञ्चमाध्यायस्य चतुर्थपादस्य आरम्भः अस्माभिः कृतः। तत्र पादशतस्य सङ्ख्यादेर्वीप्सायां मुल्लोपश्च इति सूत्रम् अस्माभिः पठितम्। तत्र लोपवचनम् अनैमित्तिकत्वार्थम् इत्युक्तम्। तत्र सूत्रार्थस्तु अस्माभिः दृष्टः एव। व्याख्यात्रा सूत्रार्थस्य स्पष्टता कृता एव यत् शब्दपूर्वकात् पादशब्दात् शतशब्दाच्च वीप्सा विशिष्टार्थवृत्तेः स्वार्थे उन् प्रत्ययः स्यात् प्रकृतेः अन्त्यस्य लोपश्च इति। परन्तु तत्र लोपवचनस्य किं प्रयोजनं? यतः पाद इत्यत्र दकारोत्तरवर्तीयः अकारः, शत इत्यत्र च तकारोत्तरवर्तीयः अकारः, तस्य तु यस्येति च इत्यनेन एव लोपः खलु भवति। अतः तस्य लोपस्य तत्र किं प्रयोजनं? तस्मिन् विषये गतपाठे चर्चा कृता। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिषु एषा एव चर्चा आसीत्। तं पक्षम् एकवारं पुनः पठामः, स्मरणमपि भविष्यति, अग्रिमे पाठे प्रवेशोऽपि भविष्यति। ततः परं तत्र उक्तं ननु उनः अकादेशे सति यस्येति च इत्येव लोपसिद्धेः इह लोपविधिः व्यर्थः इत्यत आह लोपवचननैमित्तिकत्वार्थम् इति। एवं खलु।
नाम लोपवचनं यद्वर्तते तत् अनैमित्तिकार्थत्वं भवति। लोपवचननैमित्तिकमिति न, लोपवचनम् अनैमित्तिकत्वार्थम् अस्ति। तत्र उक्तं यस्येति लोपस्य परनिमित्तकतया तस्य अचः परस्मिन् इति स्थानिवत्वात् पादः पतिति पदादेशो न स्यात्। यतोहि स्थानिवद्भावेन यदि अकारः लब्धः तर्हि पाद् इति एतावतः भागस्य यस्य स्थाने पदादेशः क्रियते तस्य भत्वाभावात् पदादेशः न सम्भवेत्। पादः पतित्यस्मै सूत्राय भत्वम् अपेक्षितं भवति। पाद इति अकारसहितस्य तु भत्वं वर्तते, परन्तु अलोपः यदि स्थानिवद्भावत्वं प्राप्नुयात्, पाद इत्यत्र दकारोत्तरवर्ती अ इति यः लोप्यते सः यदि स्थानिवद्भावं प्राप्नुयात् तर्हि अकारव्यवधानेन पाद् इति एतावतः समुदायस्य तत्र भत्वाभावात् पदादेशः न स्यात्। अपेक्षितं रूपं द्विपदिकाम् इति न स्यात्, द्विपादिकाम् इत्येव अनिष्टं रूपं स्यात् इति अग्रे इतोपि रहस्यस्य अत्र विमोचनम् अनुपदमेव उदाहरणसिद्धिसमये भविष्यति इति। एतावान् विषयः अस्माभिः तत्र गते पाठे पठितः। अधुना तावत् तद्धितेषु स्वार्थिकप्रकरणस्य अस्माकं क्रमे तत्र षष्ठः पाठः आरब्धो भवति। अस्मिन् षष्ठे पाठे अग्रे अस्माभिः पठनीयं वर्तते। कथयति अस्य तु लोपस्य, अर्थात् सूत्रेण विहितः यः लोपः वर्तते तस्य। सूत्रं किं? पादशतस्य संख्यादैर्वीप्सायां लोपश्च इति। अस्य तु लोपस्य परनिमित्तकत्वाभावेन, नाम परनिमित्तकत्वं न भवति। एवं खलु? अत्र तु परतः इदमेव अपेक्षितम् इति समयः नास्ति। कथयति स्थानिवत्वा प्रसक्तेः, अतः अयं लोपादेशः यः अचः स्थाने, नाम पाद इत्यत्र अन्त्यः यः अवर्तते अच, तस्य स्थाने अयं यः लोपादेशः प्रवृत्तः। समीचीनं। तस्य तु प्रकृते परनिमित्तत्वं नास्ति। परनिमित्तत्वं यदि नास्ति तर्हि अचः परस्मिन् पूर्वविधौ इति तत्र न प्रवर्तते। परनिमित्तः अजादेशः स्थानिवत् स्यात्, स्थानिभूतात् अचः पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये इति खलु उच्यते। अतः तथा तु अत्र किमपि न स्यात्। यतः परनिमित्तत्वमेव नास्ति, अतः एव एषः लोपः अत्र कृतः। अतश्च यस्येति च इत्यनेन एव निर्वाहे जाते अत्र लोपवचनं व्यर्थम् इति तु न शङ्कनीयं। सूक्ष्मेक्षिकया तत्र शास्त्रस्य स्वारस्यं पुरतः संस्थाप्य अस्माभिः समन्वयनं कर्तव्यम्। समीचीनम्। अग्रे कथयति तद्धितार्थ इति। अस्तु, मूले पश्यामः। मूले आदौ उक्तवान् लोपवचनम् अनैमित्तिकत्वार्थं, ततः अतो न स्थानिवत् इत्युक्तम्। समीचीनं। ततः पादः पत्, पाद् इत्यस्य स्थाने पदादेशः भविष्यति। रूपसिद्धिं करिष्यामः वयं, तत्र स्पष्टी भविष्यति। कथयति तद्धितार्थ इति समासे कृते प्रत्ययः, नाम तद्धितार्थोत्तरपदसमाहारे चैतन्येन समासे कृते, नाम समासानन्तरं समासविधानानन्तरम् अत्र प्रत्ययः भवति इत्यर्थः। समीचीनम्। अतः तत्र कथयति अग्रे कश्चन विषयः उच्यमानः वर्तते। न च वीप्सायाः प्रकृत्यर्थविशेषणतया, नाम प्रकृतिः यस्याः प्रकृतेः प्रत्ययः अत्र विधेयः वर्तते। न च वीप्सायाः प्रकृत्यर्थविशेषणतया, नाम वीप्सा तस्य प्रकृत्यर्थस्य विशेषणभूता भवति। ऊनः अर्थाभावात् कथमिह तद्धितार्थः इति समासः इति वाच्यम्। एवं खलु?
नाम पुनः अर्थः तु अत्र नोच्यते, तद्धितार्थः अत्र नोच्यते, उन् तु अत्र स्वार्थे वर्तते, स्वार्थश्च वीप्सा, एवं खलु। अतः तद्धितार्थोत्तरप्रथमाहारे च इत्यत्र तद्धितार्थे कश्चन प्रत्ययः एव नास्ति। अतः तेन समासः कुतः कथयति? उनः द्योतकतया द्योत्यार्थेन एव अर्थवत्वात्। नाम उनः द्योतकता वर्तते, अतः द्योत्यार्थेन एव तस्यापि अर्थवत्वं भवति, एवं खलु। द्योतयति पुनः अर्थम्, एवं खलु। अतः प्रकृते द्योत्यार्थेन एव तस्यापि अर्थवत्वं भवति। वीप्सार्थं द्योतयति, परन्तु वीप्सार्थद्वारा अस्य उनः अपि नाम उन् सहितस्य प्रातिपदिकस्यापि कश्चन अर्थः भवति। नाम कस्यचित् अर्थस्य निर्माणे अयं साहाय्यकः भवति। भवतु नाम प्रकृत्यर्थस्य एव अर्थकथनं, परन्तु कस्यचित् अर्थस्य तु निर्माणे अयं उन् सहाय्यकः भवत्येव। अतः तद्धितार्थत्वम् अत्र गम्यते एव। अतः तद्धितार्थोत्तरपदसमाहारे च इत्यनेन समासः अत्र कर्तुं शक्यते एव, नास्ति तत्र क्लेशः इति प्रतिपाद्यमानं वर्तते युक्त्या। अस्य च विचारस्य अवगमनाय अस्माकं क्लेशोऽपि न स्यात्, यतोहि तद्धितार्थोत्तरपदसमाहारे च इति सूत्रं सविस्तरं वयं पठितवन्तः स्मः। अग्रे कथयति उन्नयं स्त्रियामेव, मूले उक्तं खलु उन्नयं स्त्रियामेव। नाम उन्नन्तम् इदम् अथवा उन् प्रत्ययः अत्र यः विधीयमानः वर्तते सः स्त्रीलिङ्गे एव, नाम तदन्तं स्त्रीलिङ्गे एव भवति। कुतः कथयति अग्रे स्वभावादिति भावः। स्वभावः नाम शब्दस्वाभाव्यात्, शब्दस्वाभाव्यन् कुतः? लोकात्, एवं खलु। इत्यस्ति। ततः उदाह्रियते द्विशतिकाम् इति, मूले पश्यन्तु। द्वौ द्वौ पादौ ददाति, द्विशतिकां तु अनन्तरमस्ति, द्विपदिकां त्यक्तवानेव। अस्तु, वयं तद् उदाहरणं साधयामः। द्वौ द्वौ पादौ ददाति इति तत्र प्रथमम् उदाहरणं प्रदत्तं वर्तते, एवं किल। तर्हि तत्र द्वि औ पाद औ, वीप्सायां द्विर्वचनं वर्तते अत्र, द्वि औ पाद औ। ततः द्वि औ पाद औ इत्यवस्थायां, नाम समासाय तु एकमेव प्रातिपदिकं स्वीकरिष्यते, वीप्सया द्वित्वं जातं वर्तते, सः भिन्नः विषयः। सम्यक्। द्वि औ पाद औ इति स्थिते तत्र तद्धितार्थोत्तरपदसमाहारे च इत्यनेन समासः भवति। पादशतस्य सङ्ख्यादेर्वीप्सायाम् उन् लोपश्च इत्यनेन सूत्रेण उन् प्रत्ययः भवति, अपि च पाद इति शब्दस्य अन्ते यः अकारः वर्तते तस्यापि लोपः भवति। अतः द्विपाद औ। समीचीनं नैव, क्षन्तव्यः। उन् उ इत्यस्य अकादेशः भवति खलु, द्विपाद अका इति लभ्यते, द्विपादका। इदानीं पादः पत् इत्यनेन सूत्रेण पाद इत्यस्य स्थाने पदादेशः क्रियते। द्विपद अक, द्विपदक। ततः टाप् प्रत्ययः भवति, यथा उन्नन्तं स्त्रीलिङ्गे भवति स्वाभाव्यात् इत्युक्तं खलु। टापि सति प्रत्ययस्थात् कात् पूर्वः स्यात् इदाप्यसुपः इत्यनेन सूत्रेण दकारात् परतः विद्यमानः यः अकारः तस्य इत्वं भवति, द्विपदिका इति रूपं सिद्धं भवति। द्वौ द्वौ पादं ददाति, द्विपदिकां ददाति, तत्र मूले द्विपदिकाम् इति अस्ति खलु, तद् द्वितीयान्तं रूपं वर्तते, एवं खलु। इति भावः। नाम कस्यचित् वस्तुनः कार्षापणं वा
पादशब्देन चरणः तत्र चतुर्थः भागः गृह्यते अथ चतुर्थांशः वा कस्यचित् धान्यस्य वा धान्यस्य द्विपदिकां ददाति सुवर्णस्य द्विपदिकां ददाति एवं रीत्या अस्य प्रयोगाः अस्माभिः ज्ञेयाः समीचीनम् द्विशतिकाम् इति अस्ति शतान्तस्य उदाहरणं व्याख्याता कथयति व्याख्याता इदम् उदाहरणं प्रस्तुवन् अस्ति द्वे द्वे शते ददाति इति विग्रहः एवं खलु तर्हि तदेव द्वि औ शत औ तद्धितार्थोत्तरपदमाहारचित्यनेन समासः पादशतस्य संख्यादेर्विप्सायमुन् लोपश्चित्यनेन उन् प्रत्ययः भवति अन्या सर्वापि प्रक्रिया पूर्वदेव अकादेशः द्विशतक शत इत्यतर्थकारोत्तरवर्तिनः अकारस्यापि लोपः द्विशत् अकद्विशतक तदनन्तरं प्रत्यस्थातकात् पूर्वस्यादिदाप्यसुपः इत्यनेन टापि परतः इत्थं भवति द्विशतिका इति द्वितीया विभक्तेः एकवचने द्विशतिकाम् इति च रूपं तत्र सिद्धं भवति तर्हि पादान्तस्य शतान्तस्य चापि तत्र उदाहरणम् अत्र सिद्धं भवति सम्यक् अग्रे अत्र एकं वार्तिकम् अस्ति उच्यमानं वार्तिकं प्रति इङ्गितं करोति व्याख्याता कथयति पादशतेत्यादि एवं खलु कथयति वार्तिकं तत्र आदौ वार्तिकमेव पठामः आम् पादशतग्रहणम् अनर्थकम् अन्यत्रापि दर्शनात् इति कथयति नाम अस्मिन् सूत्रे पादशत इति अनयोः द्वयोः ग्रहणं न युज्यते वृथा वर्तते कुतः अनर्थक्यं कुतः अन्यत्रापि दर्शनात् नाम ये पादशत इति शब्दात् भिन्नशब्दानाम् अपि तत्र दर्शनं भवति लोपदर्शनं भवति उञ्च प्रत्ययः दृश्यते इति भावः कथयति अग्रे अनर्थकम् इति कथम् अनर्थकत्वं कथं भोः तदेव अग्रे उक्तं पादशतभिन्नव्यावृत्त्यर्थत्वाद् इत्यतः अन्यत्रापि दर्शनात् एवं खलु नाम यदि पादशतयोः एव ग्रहणमत्र क्रियेत तर्हि एताभ्यां भिन्नं यद् वर्तते तेषां तु व्यावृत्तिरेव स्यात् व्यावृत्ति नाम निवर्तनमेव स्यात् तर्हि अन्येषु प्रयोगेषु दृश्यते अन्येपि शब्दाः तर्हि तेषां सिद्धता कथं स्यात् तेषां व्यावृत्तिरेव स्यात् अतः इदं वचनमेव अत्र अनर्थकं कर्तव्यम् अनर्थकम् अस्ति इति वक्तव्यम् इति भावः समीचीनं तर्हि किं साधनीयम् इति चेत् द्विमोदकिकाम् इति साधनीयं वर्तते तदेव कथयति व्याख्याता अग्रे तदुदाहृत्य दर्शयति द्विमोदकिकाम् इति द्विमोदकिकाम् इति रूपं तु अत्र सिद्धं भवत्येव कथं विग्रहं दर्शयति द्वौ द्वौ मोदकौ ददाति इति विग्रहः तदेव द्विमोदक उन् अकादेशः एतेनैव लोपः अन्त्यस्य अतः द्विमोद अकद्विमोदक ताप् इत्वं प्रत्ययस्थातकात् द्विमोदिक द्विमोदिका सु अं द्विमोदिकां ददाति इति तत्र द्वितीयायाः सङ्गत्यर्थं तत्र कर्मपदस्य आश्रयणं कर्तव्यम् अथवा क्रिया तत्र योजनीया द्विमोदिकां ददाति नाम मोदकद्वयं द्वयं ददाति इति भावः द्विमोदकिकां क्षन्तव्यः मया द्विमोदिकाम् इति उक्तं खलु न द्विमोदकिकां द्विमोदकशब्दः खलु अक ततः भिन्नः अतः मोदक इत्यत्र अन्त्यस्य अकारस्य लोपः भवति द्विमोदकक इत्यत्र प्रत्ययस्थातकादपूर्वस्यादिदाप्यसुपत्यनेन इत्वे सति द्विमोदकिकाम् इति रूपं तत्र सिद्धं भवति इति एतावान् विशेषः
अस्मिन् सूत्रे अत्र भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं वर्तते एवं दण्डव्यवसर्गयोश्च इति। तत्र दण्डश्च व्यवसर्गश्च दण्डव्यवसर्गौ तयोः दण्डव्यवसर्गयोः इति सप्तमी विभक्तेः द्विवचनान्तं पदं भवति। च इति तु अव्ययपदं भवति। एवं किल? प्रकृते पादशतस्य संख्यादेर्वीप्सायां लोपश्च इति समग्रमपि सूत्रम् अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते चापि अधिकाराः अत्र लभ्यन्ते। समीचीनम्। ततः तत्र उच्यते उन् स्यादिति। अर्थः कः? समग्रः अर्थः। मूले तु शेषपूर्णेन अर्थः उक्तः, व्याख्याता अर्थं कथयन्नस्ति। संख्यादेः पादशतात् दण्डव्यवसर्गयोः गम्ययोः वुन् स्यात् प्रकृतेः अन्तलोपश्च इत्यर्थः। एवं खलु? तत्र संख्यापूर्वकः पादशब्दः यदि भवति अथवा शतशब्दः भवति, एवं खलु, ताभ्यां तत्र दण्डार्थः अथवा व्यवसर्गार्थः गम्यमानः भवति। एवं खलु? तदा अपि तत्र उन् प्रत्ययः भवति, पाद अपि च शत इत्यनयोः लोपः भवति। नाम इत्यनयोः अन्ते यः वर्तते तस्य लोपः भवति इति भावः। समीचीनम्। अग्रे कथयति दण्डनं दण्डः। एवं खलु? दण्डः दण्डनं भवति। अग्रे कथयति बलात् कृत्य द्रव्यग्रहणं ददातु, अपेक्षितं मह्यमेव ददातु इत्यं रीत्या बलपूर्वकं यद्द्रव्यं गृह्यते अथवा बलपूर्वकं द्रव्यग्रहणं यद् क्रियते तत् दण्डनम् इत्युच्यते। एवं खलु? अग्रे कथयति व्यवसर्गो दानं। व्यवसर्गशब्दस्य अर्थः भवति दानम्। एवं खलु? तर्हि तत्र उभयोः अपि अर्थः उक्तः। दण्डनं किं भवति इत्यपि व्याख्यात्रा बोधितं, व्यवसर्गः कः भवति इत्यपि बोधितं। सम्यक्। अग्रे कथयति ननु पूर्वेण सिद्धे किमर्थम् इदम् इत्यतः। नाम इदं विधानं तु प्राक्तनेन सूत्रेण अपि साधयितुं शक्यते। उन् प्रत्ययः अपेक्षितः, अपि च पादान्तः शब्दः, शतान्तश्च यः शब्दः तस्य अन्त्यस्य अकारस्य लोपः भवेत् इति एव खलु अपेक्षितं, वा न वा? अतः तत्र कुतो वा न प्राक्तनसूत्रेण एव सिद्धिः उच्यताम्। इदं सूत्रं कुतः तत् कथयति। अवीप्सार्थमिदं, मूले पश्यन्तु, अवीप्सार्थमिदं। पूर्वं तु वीप्सायाम् उक्तम्, अत्र अवीप्सायाम् अपि भवतु एतदर्थमिदं सूत्रम् आरब्धं। परन्तु तत्र दण्डनम् अपि च तत्र व्यवसर्गः इत्येतद् द्वयमेव तत्र अर्थत्वेन अपेक्षितं भवति। उदाह्रियते द्वौ पादौ दण्डित इति मूले पश्यन्तु। द्वौ पादौ दण्डितः द्विपदिकां। रूपे भेदः नास्ति, रूपसिद्धिः यत्पूर्वं द्विपदिकाम् इति साधितं तद्वत्। प्रकृते अपि द्विपदिकामिति द्वितीयान्तं भवति। अतः तस्मात् तत्र काचित् क्रिया वा तत्र अध्याहार्या। एवं नाम तदेव उन् पादशब्दस्य लोपः, तदनन्तरम् इत्वम् इत्यादीनि सर्वाणि कार्याणि अत्र पूर्वदेव ज्ञेयानि। सम्यक्। ततः अग्रे कथयति
ननु अस्तु अवीप्सार्थमिति उक्तमेव अग्रे द्वौ पादौ इत्यपि उक्तमेव द्वौ पादौ दण्डितः बलात् कृत्य ग्राहितः इत्यर्थः बलपूर्वकं ग्राहितः इति अर्थः अस्य उदाहरणस्य वक्तव्यः इति एकम् अन्यदपि उदाहरणं दत्तमस्ति मूले द्विशतिकां व्यसृजति ददाति इत्यर्थः ददाति इत्यस्य द्विपदिकाम् इत्यत्रापि अन्वयः कर्तव्यः द्विशतिकां तर्हि द्वेशते व्यसृजति विसृजति अर्थात् ददाति इत्येव अर्थः सर्वापि प्रक्रिया प्राग्वदेव वर्तते तद्धितार्थोत्तरपदसमाहारे च इत्यादि या प्रक्रिया वर्तते सा सर्वापि अत्र सम्बध्यते पूर्वदेव द्विशतिका इति अर्थः साध्यते नैव उदाहरणं साध्यते अर्थस्तु पूर्वदेव भवति इति नैव अर्थस्तु भिन्नः भवति इति विशेषः तावदेव रूपं पूर्ववत् अर्थः प्रकृते उक्तः च यः सः समीचीनम् एतावान् विशेषः अस्मिन् सूत्रे भवति इदानीं वयम् अग्रिमं सूत्रं पठामः अग्रे सूत्रं वर्तते स्थूलादिभ्यः प्रकारवचने कन् इति तत्र सूत्रे प्रथमं पदं भवति स्थूलादिभ्यः इति तदिदं पञ्चम्यन्तं भवति पञ्चमी विभक्तेः बहुवचनान्तं भवति एवं खलु प्रकारवचने इति सप्तम्यन्तं भवति सप्तमी विभक्तेः एकवचनान्तं भवति कन् इति प्रथमान्तं भवति समीचीनं स्थूलः आदिः येषां ते स्थूलादयः तेभ्यः स्थूलादिभ्यः प्रकारवचने इति सप्तम्यन्तं भवति कन् इति प्रथमान्तं भवति प्रकारञ्चैतद्वचनम् अथवा प्रकारस्य वचनं प्रकारवचनम् इति वा तत्र विग्रहः कर्तव्यः अस्तु विशेषः अग्रे उदाहरणकथनवेलायां स्फुटः स्यात् कथयति ततः पूर्वमत्र किं किम् अनुवर्तते इत्यपि द्रष्टव्यं वस्तुतः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च महाविभाषा तु अस्ति एव सर्वत्र एतावन्तः अधिकाराः वर्तन्ते अन्यः सूत्रार्थः अत्रैव सन्निहितः वर्तते कथयति प्रकारः भेदः सादृश्यञ्च प्रकारशब्दस्य भेदः इति वा सादृश्यम् इति वा च अर्थः भवति कुतः कथयति व्याख्यानात् उदाहरणानि तेषु अर्थेषु दृश्यन्ते अतः कृत्वा इति भावः कथयति तद्वति वर्तमानात् यथा योगं कन्नित्यर्थः अतः तादृशे अर्थे वर्तमानं यत् प्रातिपदिकं तस्मात् कन् इति प्रत्ययो भवति इति अर्थः तत्र उच्यते अग्रिमं विवरणमपि द्रक्ष्यामः परन्तु ततः पूर्वं स्थूलादिगणे के शब्दाः वर्तन्ते पठिताः तं गणम् एकवारं पठामः तत्र स्थूल अणु माषेषु माष इषु इति पृथक्तया अपि दृश्यते कृष्ण तिलेषु यवव्रीहिषु इक्षु तिल पाद्य तदनन्तरं कानिचन गणसूत्राणि वर्तन्ते यथा कालवदातसुरायां गोमूत्र आच्छादने सुरा अहू जीर्णशारिषु तदनन्तरं पत्रमूलसमस्तो व्यस्तश्च प्रायः इदमपि तत्र गणसूत्रमेव स्यात् तदनन्तरं कुमारीपुत्र कुमारीश्वशुर मणि इति एतावन्तः शब्दाः अत्र वर्तन्ते विद्यमानाः समीचीनम् अग्रे उच्यते व्याख्यात्रा जातीयरोपवादः मूले उक्तं जातीयरः अपवादः तत्र प्रकारवचने जातीयर् इति खलु अस्माभिः पठितं प्रकारवचने थाल् इत्यपि पठितं प्रकारवचने जातीयर् इत्यपि पठितम् एवं खलु अतः अत्र उच्यते जातीयरः अयम् अपवादो भवति इति भावः
कथयति एतेन अयमपि तद्वदेव प्रकारवति भवति न तु प्रकारमात्रे इति सूचितं। नाम प्रकारवत्तः अर्थे अयं प्रत्ययः प्रयुज्यते, प्रकारमात्रार्थे तु न प्रयुज्यते इति भावः। सम्यक्। उदाहरणम् अधुना पश्यामः। अग्रे उच्यते चञ्चत्क इति। तत्र कथयति चञ्चधातुश्चलने इति। चञ्चधातुः यः वर्तते सः धातुः चलनार्थे वर्तते। एवं किल। कथयति अचञ्चन्नपि चञ्चन्निव दृश्यते सः चञ्चत्कः। उदाहरणं किं चञ्चत्कः इति वर्तते किल। अतः चञ्चन्निव इति तत्र वस्तुतः विग्रहः भवति, यतः प्रकारवचने इत्युक्तं खलु। अतः वस्तुतः अर्थः अत्र बोधः अत्र कः जायते, चञ्चन्नपि तत्र नाम चञ्चन् अर्थात् चलन्। अचञ्चन्नपि यः चञ्चन्निव दृश्यते, नाम यः चलन् नास्ति तथापि चलन्निव दृश्यते सः चञ्चत्कः भवति। अत एव चञ्चलः इत्यादयः अपि प्रयोगाः साध्यन्ते खलु, ते अस्मादेव धातोः सिद्ध्यन्ति, चञ्चधातोः। एवं किल। चञ्चधातुश्चलने इत्युक्तमेव खलु। अतः अग्रे कथयति यथा स्पन्दमानस्वच्छजलमध्यवर्ती मणिः। एवं खलु। यथा स्पन्दमानः यथा स्पन्दते किं कश्चन मणिः स्वच्छजलमध्यवर्ती, नाम स्वच्छे जले यदा कश्चन मणिः यथा स्थापितः भवति तथा इति भावः। अतः चञ्चत्कः इति प्रयोगः तत्र सिद्धो भवति। समीचीनं। ततः बृहत्कः इति उदाह्रियते। एकं रूपं नाम तर्हि तत्र अवगतं किल भवद्भिः। चञ्चत् इति वस्तुतः शत्रन्तात् कन् प्रत्ययः अत्र वर्तते, परन्तु ततः पूर्वं वार्तिकं खलु अस्ति, व्याख्यात्रा तस्य चर्चा एव न क्रियते वा न वा। किञ्च स्थूलादिभ्यः प्रकारवचने कन् इत्यस्य उदाहरणानि एव न दृष्टानि प्रायः। तत्र अविशेषात् न उक्तवान्। अस्तु, वयं पुनः सूत्रं प्रति गच्छामः। तत्र उदाहरणानि सन्ति। स्थूलकः, अणुकः, स्थूल अणु माशेषु इत्यादयः शब्दाः पठिताः खलु तत्र। अतः स्थूलप्रकारः स्थूलकः, स्थूल इति प्रथमान्तात् कनि सति स्थूलकः इति रूपं सिद्धं भवति। स्थूलेन तुल्यः इति अर्थः। स्थूल यतः प्रकारत्वं खलु गम्यते, अतः प्रकारत्वस्य च अर्थः उक्तः एव वा न वा। प्रकारः भेदः सादृश्यञ्च इति उक्तमेव। अतः स्थूलसमानः स्थूलतुल्यः इति वा तत्र अर्थः भवितुम् अर्हति स्थूलकः इत्यस्य। कनः नकारः इति संज्ञकः भवति, स्थूलकः इति लभ्यते। एवम् अणुकः, एवं खलु अणुप्रकारकः इति भावः। समीचीनम्। उभयत्रापि स्थूलादिभ्यः प्रकारवचने कन् इत्यनेन कन् इति प्रत्ययो भवति इति भावः। अधुना आगच्छामः वार्तिकं प्रति। तत्र वर्तते वार्तिकं चञ्चद्बृहतोरुपसङ्ख्यानम् इति। अस्य अर्थः कः अस्ति, अर्थः आदौ द्रष्टव्यः सम्यक्। नाम प्रकारवत्यर्थे विद्यमानः यः चञ्चत् इति शब्दः अथवा बृहत् इति शब्दः इति आभ्यां द्वाभ्यां शब्दाभ्यामपि कन् इति प्रत्ययः भवति इत्यर्थः। समीचीनं। कथयति आम्, अधुना आगच्छन्तु उदाहरणं प्रति। चञ्चत्कः इति उदाहरणं साधनीयं। चञ्चन्निव इति तस्य विग्रहः कर्तव्यः। चञ्चधातुश्चलने अचञ्चन्नपि यश्चञ्चन्निव दृश्यते सः चञ्चत्कः भवति इति तत्र उच्यते। एवं खलु। अतः चञ्चत् इति शब्दात् कनि सति चञ्चत्क इति रूपं सिद्ध्यति। सुप्रत्यये सति सस्यरुत्वविसर्गे सति चञ्चत्कः इति प्रयोगः तत्र सिद्धः भवति। तस्य विषये कथयति यथा स्पन्दमानस्वच्छजलमध्यवर्ती मणिः इति।
समीचीनं। बृहत् कः इति अग्रे अस्ति उदाहरणम्। अबृहन्नपि बृहन्निव दृश्यते सः बृहत् कः। एवं खलु कथयति बृहदाख्यासामविशेषो वा इति। एवं खलु बृहदाख्य असामविशेष वा सामविशेषो वा इति। बृहदाख्या इति कथयन् अस्ति, आख्यासाम् इति चेत् बृहदाख्य असामविशेषः इति तत्र अर्थः जायते तर्हि अन्यथा। इति अर्थः अत्र उक्तः। समीचीनम्। अत्रैव वार्तिकान्तरं वर्तते। किं कथञ्च सुराया अहौ इत्यस्ति। एवं किल किम् उच्यते गणसूत्रमिदं नाम इदं गणसूत्रं वर्तते। ततः उच्यते प्रकारवचने कन् इति शेषः। कोऽर्थः अर्थः कः तदेव अग्रे कथयन्नस्ति। सुरायाः अहौ एव इति नियमार्थम् इदं नाम सुराशब्दात् अहौ नाम सर्पार्थे एव तत्र कन् प्रत्ययः भवति सुरकः। तर्हि सुरा क इति लभ्यते। तथा केणः इति ह्रस्वः सुरक सुरकः इति रूपं च तत्र सिद्धं भवति। सम्यक्। सुरकः अर्थात् सर्पः इति भावः। ततः अग्रे सूत्रम् अस्ति, अग्रिमं सूत्रं पठामः। तच्च वर्तते एवम्। अनत्यन्तगतौ क्तात् इति। अनत्यन्तगतौ इति सप्तम्यन्तं रूपं भवति, क्तात् इति च पञ्चम्यन्तं भवति। समीचीनम्। तत्र अन्त्या चासौ गतिश्च अन्त्यगतिः। सम्यक्। न अन्त्यगतिः अनत्यन्तगतिः। तस्याम् अनत्यन्तगतौ इति नञ्तत्पुरुषसमासः भवति। सप्तमी विभक्तेः एकवचनं च अत्र भवति। क्तात् क्तात् इति पञ्चम्यन्तं भवति। पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति। समीचीनं। ततः सूत्रस्य अर्थः द्रष्टव्यः वर्तते। व्याख्याता किं कथयति इत्यपि पश्यामः। कथयति अत्यन्तगतिः अशेषावयवसम्बन्धः। एवं खलु। अशेषावयवसम्बन्धः नाम सर्वेपि अवयवाः ये वर्तन्ते तेषां सम्बन्धः, मितः सम्बन्धः कश्चन, सः अनत्यन्तगतिः इत्युच्यते। तदभावः अनत्यन्तगतिः नाम अनत्यन्तगतिः अथवा नाम अशेषावयवसम्बन्धः यः वर्तते तस्य अभावः अनत्यन्तगतिः इत्युच्यते। एवं खलु। तस्यां गम्यमानायां तान्तात् कन्नित्यर्थः। अतः अनत्यन्तगतौ गम्यमानायां क्तान्तात् प्रत्ययात् कन् इति प्रत्ययः भवति इति अर्थः तत्र अस्माभिः अवगन्तव्यः भवति। एवं खलु। तर्हि उदाह्रियते छिन्नकं भिन्नकम् अभिन्नकम् इति त्रीणि उदाहरणानि दत्तानि वर्तन्ते। छिन्नकं व्याख्याता कथयति किञ्चित् अवयवावच्छेदेन छिन्नम् इत्यर्थः। एवं खलु। छिन्न इति प्रथमान्तात् प्रकृते अनत्यन्तगतौ तात् इत्यनेन सूत्रेण तत्र कन् प्रत्ययः भवति। यथा छिन्नशब्दः छेदने इति धातोः क्तप्रत्ययः विधीयते यदि तर्हि छिन्न इति प्रयोगः भवति। ततः कन् प्रत्ययः क्रियते, कनः क अवशिष्यते, छिन्नक छिन्नक इति भवति। सम्यक्। ततः सु तस्य छिन्नकम् इति सिद्धं भवति। कोऽर्थः यद्यपि उक्तमेव
किञ्चिद् अवयवावच्छेदेन छिन्नम् इति। नाम मध्ये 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 यस्य कर्तनम् अथवा छेदः जातः भवति तादृशं समीचीनं। प्रकृतसूत्रेण कन् प्रत्ययः कृतः, एतावानेव विशेषः। समीचीनं। ततः द्वितीयमपि रूपं दत्तं खलु, तत्र भिन्नकम्। अत्रापि तथैव विग्रहः, नाम किञ्चिद् अवयवावच्छेदेन भिन्नं। कन् प्रत्यये सति भिन्नकम्। एतत् भिन्नशब्दः क्तान्तः वर्तते, अतः कन् प्रत्यये सति भिन्नकम् इति सिद्ध्यति। एवं खलु। ततः तत्र अभिन्नकम् इत्यपि भवति। तत्र अभिन्न नैपूर्वकत्वात् भिन्न इति क्तान्तम् अस्ति एव, अतः क्तान्तात् कनि सति तदेव अनत्यन्तगत्यर्थे कनि सति अभिन्नकम् इत्यपि रूपं तत्र भवति इति भावः। समीचीनम्। एतावान् विशेषः अस्मिन् सूत्रे वर्तते। इदानीं वयम् अग्रिमं सूत्रमत्र पठामः। अग्रे सूत्रं वर्तते एवं। न सामि वचने, तत्र न इति अव्ययं भवति। सामि वचने इति तु सप्तम्यन्तं पदं भवति, सप्तमीविभक्तेः एकवचनान्तं भवति। समीचीनम्। प्रकृते अनत्यन्तक्तौ क्तात् इत्यस्मात् सूत्रात् क्तात् इत्यनुवर्तते। स्थूलादिभ्यः प्रकारवचने कन् इत्यतः कन् इति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। समीचीनं। तत्र सूत्रार्थः द्रष्टव्यः वर्तते। ततः पूर्वं कथयति, वचनग्रहणं पर्यायलाभार्थमिति मत्वा आह सामि पर्याये उपपदे इति। एवं खलु। वचनग्रहणं कुतः कर्तव्यं? न सामौ अथवा न सामि इत्येव खलु किमपि वक्तुं शक्यते। अतः तत्र उक्तं सामि पर्याये उपपदे क्तान्तात् न इति। नाम सामिशब्दस्य यः अर्थः, तस्मिन् अर्थे ये शब्दाः व्यवहृताः वर्तन्ते, सामिपर्यायाः नाम साम्यर्थे ये विहिताः वर्तन्ते, ते यदा उपपदत्वेन भवन्ति तदा क्तान्तात् न कन्। तर्हि क्तप्रत्ययान्तः यदि कश्चन वर्तते तस्मात् कन् प्रत्ययः न भवति इत्युच्यते। तत्र एतावद् उक्त्वा, नाम सूत्रार्थादिकम् उक्त्वा ततः परम् उदाहरणं कथयति। उदाहरणं च वर्तते एवं। सामीकृतम् इति कथयति। सामीत्यव्ययम् अर्धे। सामी इति यदव्ययं वर्तते तदव्ययम् अर्धार्थे वर्तते। सामी इति समासः इति समाससूत्रमेव अस्माभिः तत्र पूर्वं पठितं वर्तते। एवं खलु। ततः अर्धकृतम्। आदौ तत्र सामीकृतमिति साधितं खलु। तत्र सामीकृत इति क्तान्तशब्दः वर्तते। तस्मात् यः कन् प्रत्ययः भवति अथवा सम्प्राप्तः भवति तस्य तत्र कनः लोपः न भवति। मानव न सामि वचने न इति निषेधवशात् नैव कन्नेव न भवति। क्षन्तव्यः, लोपः न भवति इति न, परन्तु कन् प्रत्ययः एव न भवति। यदि केनापि सूत्रेण प्राप्यमाणः वर्तते कन्, तर्हि तस्य लोपः एव न भवति। प्राप्यमाणः वर्तते वा न वा इत्यपि द्रष्टव्यं वर्तते। तदग्रे चर्चा करिष्यते। वस्तुतः अत्र कन् प्राप्यते वा न वा इति, परन्तु लोपः विहितः वर्तते। क्षन्तव्यः, कनः निषेधः उक्तः वर्तते। अतः निषेधकारणात् तु इत्थमेव सद्यः ज्ञायमानं वर्तते यत् प्रकृते यः कन् वर्तते तस्य
कणः तत्र लोपः न जातः नाम लोपः अत्र प्राप्यमाणः वर्तते, अतः तस्य निषेधः प्राप्यमाणस्य कणः अत्र क्रियमाणः वर्तते इति भावः। समीचीनम्। ततः कथयति अर्धकृतं, कथयति अर्धं कृतम् इति कर्मधारयः। सामी अस्तु, तर्हि अत्रापि अर्धकृत् इति शब्दात् यः कन्, यदि च कश्चन कन् प्राप्यमाणः वर्तते तस्य निषेधः एतेन सूत्रेण क्रियते। केन? न सामि वचने, तावदेव। अतः तत्र अर्धकृतम् इत्येव प्रयोगः भवति। सम्यक्। ततः कथयति सामीत्यस्य क्रियाविशेषणत्वेन कारकत्वात् समुदायस्य क्तान्तत्वम्। एवं खलु? सामीति क्रियाविशेषणत्वं भवति, अतः तस्य कारकत्वं वर्तते। क्रियाविशेषणत्वात् कारकत्वं, क्रियाविशेषणत्वात् क्रियाविशेषणानां कर्मत्वात् द्वितीया च तत्र उच्यते, सिद्धान्त्यते। तदस्माभिः समासेषु श्रुतम्। कथयति सामीत्यस्य क्रियाविशेषणत्वेन कारकत्वात् समुदायस्य क्तान्तत्वं, नाम समुदायस्य प्रकृते क्तान्तप्रत्ययान्तत्वं भवति। कुतः? कृतग्रहणे गतिकारकपूर्वस्यापि ग्रहणात्, नाम सः नियमः तत्र वर्तते। नाम कृद्ग्रहणं यदि कर्तव्यं, कृतकः अत्र क्तप्रत्ययः वर्तते, अतः कृतग्रहणे गतिकारकपूर्वस्यापि ग्रहणं भवति इति न्यायात्। समीचीनम्। इति कश्चन विषयः अत्र उक्तः। इदानीम् अग्रे किमुच्यमानम् अस्ति तदपि पश्यामः। अग्रे कथयति ननु इह अनत्यन्तगतेः प्रकृत्या एव अभिहितत्वात्, अनत्यन्तगतिः या वर्तते, एवं किल, अनत्यन्तक्तौ उक्तात् इति उच्यते खलु। अपि च न सामी वचने, अनत्यन्तक्तौ उक्तात् कन् प्रत्ययः भवति इति खलु उक्तं। तस्यैव कनः निषेधः न सामी वचने इत्यनेन उच्यमानः वर्तते इति अस्ति खलु। तर्हि तत्र उच्यते ननु इह अनत्यन्तगतेः प्रकृत्या एव अभिहितत्वात्, नाम अनत्यन्तगतिः या वर्तते सा प्रकृत्या अभिहिता वर्तते। अभिहिता यदि अस्ति तर्हि तत्र एकः प्रयोगः, उक्तार्थानामप्रयोगः। येषाम् अर्थाः उक्ताः वर्तन्ते तेषां प्रयोगः न कर्तव्यः, अप्रयोगः भवति। कथयति इति न्यायेन पूर्वसूत्रविहितस्य कनः अप्रसक्तेः, नाम उक्तार्थानामप्रयोगः इति न्यायं पुरस्कृत्य प्रकृत्या एव अनत्यन्तगतिः उक्ता भवति। अतः तादृश अनत्यन्तगतार्थापन्नस्य प्रातिपदिकस्य स्वार्थे कन् प्रत्ययः वक्तव्यः इति नास्ति, यतोहि उक्तार्थानामप्रयोगः इति कृत्वा अर्थः तत्र उक्तः भवति। तदेव कथयति इति न्यायेन पूर्वविहितस्य कनः अप्रसक्तेः, नाम प्राक्तनसूत्रं यद् वर्तते अनत्यन्तक्तौ उक्तात्, तेन यः कन् विधीयते तस्य तु अत्र सर्वथा अप्रतीतिरेव भवति, अप्रसक्तिरेव भवति, नाम तस्य सम्प्राप्तिरेव न भवति। सम्प्राप्तिश्च कुतो न भवति इत्येतस्मिन् विषये सद्यः एव तत्र उक्तार्थानामप्रयोगः इति तत्र दर्शितमेव। एवं किल। कथयति पूर्वसूत्रविहितस्य कनः अप्रसक्तेः इह तन्निषेधः व्यर्थः इति शङ्कते। तर्हि यदि प्रवृत्तिरेव नास्ति कनः क्तान्तात्, तर्हि तस्य निषेधाय न सामि वचने इति वचनं तत्र कर्तव्यम् इति नास्ति। शङ्कते अनत्यन्तगतेरिति मूले पश्यन्तु। अनत्यन्तगतेः इह प्रकृत्या एव अभिधानात् पूर्वेण कन्न प्राप्तः, एवं खलु। नाम अनत्यन्तगतेः अत्र प्रकृत्या एव अभिधानत्वं भवति खलु, अर्थस्य उक्तत्वं भवति, अतः उक्तार्थानामप्रयोगः इत्युच्यते। अतः कन् पूर्वेण कन् अत्र न प्राप्तः, एवं खलु। परिहरति नाम
सूत्रवैयर्थ्यं तर्हि स्यात्, परन्तु तथा नास्ति। तत्र परिहारः अस्ति। अत्र किमपि ज्ञाप्यते सूत्रकारेण। कथयति, किं कथयति? इदमेवेति मूले पश्यामः। तत्र उक्तम् इदमेव इति। इदमेव निषेधसूत्रम् अत्यन्तस्वार्थिकमपि कनं ज्ञापयति इति। एतेन सूत्रेण निषेधः कृतः इति कृत्वा अयं निषेधः ज्ञापयति यत् क्वचित् अत्यन्तस्वार्थिकोऽपि कन् विधीयते इति। व्याख्याता कथयति तथापि इति पूर्वम् अध्याहार्यं, नाम इदमेव इत्यतः पूर्वं तथापि इति अध्याहृत्य योजनीयम् इति भावः। तथापि इदमेव निषेधसूत्रम् अत्यन्तस्वार्थिकमपि कनं ज्ञापयति इति भावः। एवं खलु? ततः ज्ञापयति इत्यत्र उच्यते न ह्ययम् अनत्यन्तगतौ इति कनः प्रतिषेधः। अनत्यन्तगतौ उक्तात् इत्यनेन प्राप्तस्य कनः प्रतिषेधः नास्ति। कथयति किं तर्हि अत्यन्तस्वार्थिकस्य कनः? अत्यन्तस्वार्थिकः यः कन् वर्तते तस्य अयं निषेधः। कः? नसामि वचने। तत्र च इदमेव ज्ञापकं भवति। नाम अत्यन्तस्वार्थिकः अपि कन् भवति, तत्र इदमेव ज्ञापकं भवति। नसामि वचने इति निषेधः एव ज्ञापकः भवति। अतः अत्यन्तस्वार्थिकः कन् अत्र वर्तते इत्यत्र किं सूत्रमिति पृच्छन्ति बहवः। अवधानं कुर्वन्तु अत्र। इति पृच्छन्ति। इति सूत्रं नास्ति, तज्ज्ञापकबलात् सिद्ध्यति भोः। ज्ञापनं तत्र एतेन सूत्रेण क्रियते। नसामि वचने इत्येव तत्र ज्ञापकं भवति। कथयति अन्यथा तद्वैयर्थ्यात् इति भावः। अन्यथा तु तस्य वैयर्थ्यमेव स्यात्, तस्य प्रयोजनमेव न स्यात्। एवं खलु? अग्रे उच्यते बहुतरमेव बहुतरकम् इति अग्रे उदाह्रियते। बहुतरमेव बहुतरकम् इत्युच्यते। तत्र तदेव स्वार्थे एव खलु। अतः स्वार्थस्तु गम्यमानः अस्ति एव। अतः एव तत्र उच्यमानं वर्तते बहुतरम् एव बहुतर्कं। बहुतर इति तर्बन्तात् स्वार्थे कनि सति बहुतर्कम् इति रूपं तत्र सिद्धं भवति। एवं खलु? अग्रे कथयन्नस्ति भाष्ये तु इदं सूत्रं प्रत्याख्यातं। नाम तत्र तु अस्य सूत्रस्य प्रत्याख्यानमेव कृतं वर्तते भाष्यकारेण इति भावः। अग्रे उच्यते तमवाद्यन्तात् स्वार्थे कन् वक्तव्यः इति वचनेन यावादित्वात् वा स्वार्थे कन बहुतरकं बहुतरकं सुकरतरकं सुकरतरशब्दादपि कन् सुकरतरकम् इत्यादि सिद्धम् इति तदाशयः। नाम भाष्ये एवं प्रकारान्तरेण तत्र सिद्धिः उक्ता वर्तते। अतः तस्याः प्रकारान्तरेण कृतायाः सिद्धेः अयं तत्र आशयो भवति इति भावः। अस्तु, भाष्यस्य विषयः अपि अस्माभिः श्रोतव्यः। सद्यः तु सूत्रकारं दृष्ट्या अस्माभिः पठ्यमानं वर्तते। सिद्धान्तान् स्वीकृत्य एव वयं पठन्तः स्मः, परन्तु मूले यावन्तं विषयं ग्रन्थकारः उक्तवान् वर्तते तावन्तं विषयमादाय एव अस्माभिः तत्र भवति प्रवर्तनीयम्। अस्तु इति अस्मिन् सूत्रे विद्यमानः कश्चन विशेषः। अधुना अत्र अग्रे सूत्रं वर्तते एवं बृहत्या आच्छादने इत्यस्ति। सूत्रस्य पदच्छेदः द्रष्टव्यः वर्तते। बृहत्याः पञ्चमी विभक्तेः एकवचनान्तम् इदं रूपं भवति।
आच्छादने इति सप्तम्यन्तं भवति, सप्तमीविभक्तेः एकवचनान्तं रूपं भवति। तत्र स्थूलादिभ्यः प्रकारवचने कन्नित्यस्मात् सूत्रात् कन्नित्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। तत्र व्याख्याता कथयति कन्निति शेषः बृहत्येव बृहतिका। उदाहरणं तत्र प्रस्तूयते किल, आदौ तत्र उक्तं सूत्रार्थत्वेन उक्तं कन् स्यात्, नाम कन् इति भवति, परन्तु कस्मिन् अर्थे? आच्छादने। कथयति द्वौ प्रावारोत्तरासङ्गमौ समौ बृहतिका इत्यमरः इत्युच्यते। नाम तत्र उत्तरीयं वस्त्रं यदुच्यते तस्य कृते उच्यते। कथयति व्याख्याता बृहति एव बृहतिका, उत्तरीयं वासः, वासः नाम वस्त्रं, वासः वाससि वासांसि एवं रीत्या यदा उच्यते तथा। एवं खलु। अग्रे कथयति द्वौ प्रावारेति, अमरकोशस्य उदाहरणं दत्तं खलु, तत्र कथयति अमरवाक्यमिदं, नाम अमरकोशे पठितम् इदं वाक्यं भवति इति भावः। सम्यक्। तत्र च अमरकोशस्य वाक्ये बृहतिका इति प्रयोगं वयं पश्यन्तः स्मः एव। समीचीनम्। इति कश्चन विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रम् अत्र पठामः। अग्रे सूत्रं वर्तते अषडक्षाशितं वलङ्कर्मालं पुरुषाद्युत्तरपदात् खः इति। इत्यस्ति अग्रिमं सूत्रम्। तत्र सूत्रस्य पदच्छेदः आदौ द्रष्टव्यः। प्रकृते अषडक्षाशितङ्कुलं पुरुषाद्युत्तरपदात् इति एकं पदं भवति, पञ्चम्यन्तं पदं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। खः, खः इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। समीचीनं। कथं विग्रहः प्रथमपदस्य? अषडक्षश्च अशितङ्गुश्च अलङ्कर्म च अलं पुरुषश्च अध्युत्तरपदञ्च। अषडक्षाशितङ्कुलङ्कर्मालं पुरुषाध्युत्तरपदं, तस्मात् अषडक्षाशितङ्कुलङ्कर्मालं पुरुषाध्युत्तरपदात् एवं रीत्या पञ्चमी विभक्तेः एकवचनम् अत्र भवति। एवं खलु। तत्र समाहारद्वन्द्वः भवति इत्यपि अवगन्तव्यम्। अध्युत्तरपदात् अत्रापि विग्रहः अस्ति। अधि उत्तरपदं यस्य तद् अध्युत्तरपदं, बहुव्रीहिः इति च समासः तत्र भवति इति अस्माभिः स्मर्तव्यम्। एवं खलु। तत्र कथयति एषः व्याख्याता किं शेषपूर्णमिदम्, अर्थात् मूले पश्यन्तु। स्वार्थे, स्वार्थे किं? स्वार्थे खप् प्रत्ययः, परन्तु केभ्यः इत्यादिकमपि वक्तव्यं खलु। अतः तत्र कथयति अषडक्ष अशितङ्गु अलङ्कर्मन् अलं पुरुष एतेभ्यः उत्तरपदाच्च सर्वे स्वार्थे खः स्यात् इत्यर्थः। अध्युत्तरपदाच्च, उत्तरपदात् इति न, अध्युत्तरपदाः ये शब्दाः वर्तन्ते तेभ्यः स्वार्थे कन् प्रत्ययः भवति इति सूत्रस्य अर्थः। एवं खलु। अतः सूत्रार्थः तु अस्माभिः दृष्टः, उदाहरणम् अत्र अधुना द्रष्टव्यं वर्तते। अस्य सूत्रस्य तावत् यानि उदाहरणानि सम्भवन्ति तानि उदाहरणानि वयम् अग्रिमे पाठे द्रक्ष्यामः। यतोहि अस्मिन् पाठे तत्र उदाहरणानि ततश्च प्रत्युदाहरणानि अपि सन्ति, सैद्धान्तिकाः अपि केचन विचाराः मध्ये वर्तन्ते, तान् पश्चादेव द्रक्ष्यामः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च
वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु स्वार्थिकप्रकरणस्यास्य अस्माकं क्रमे एषः तत्र षष्ठः पाठः सम्पन्नतां गतः। अग्रिमे पाठे पुनः मिलामः। तावता सर्वेभ्यः श्रोतृभ्यः नमः।